ओम श्री गणेशाय नमः। बुध स्तोत्र। पीतांबरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व प्रियंगो कनकाश्यामं रूपेण प्रियतं बुधं सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम्। सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम्। उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः। शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः। श्यामः स्थिरालस्वकराविधिज्ञ कौतूहली कोमलवाग्विवासी रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः। अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः। गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः केतकी द्रुमपत्राभा इन्द्रविष्णु पूजितः। ज्ञेयो बुधः पण्डितस्वः रोहिणस्व सोमजः कुमारो राजपुत्रस्व ससेव शशिनन्दनः। गुरुपुत्रस्वतारेयो विबुधो बोधनस्तदा सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः। एतानि बुधनामानि प्रातःकाले पठेन्नरः बुद्धिर्विवृद्धा तायान्ति बुधपीडा न जायते। ओम श्री गणेशाय नमः। बुध स्तोत्र। पीतांबरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व प्रियंगो कनकाश्यामं रूपेण प्रियतं बुधं सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम्। सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम्। उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः। शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः।
श्यामः स्थिरालस्वकलाविधिज्ञ कौतूहली कोमलवाग्विवासी रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः केतकी द्रुमपत्रावा इन्द्रविष्णु पूजितः गेयो बुधः पण्डितस्वः रोहिणस्व सोमजः कुमारो राजपुत्रस्व ससेव शशिनन्दनः गुरुपुत्रस्वतारेयो विबुधो बोधनस्तदा सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः एतानि बुधनामानि प्रातःकाले पठेन्नरः बुद्धिर्विवृद्धा तायान्ति बुधपीडा न जायते। ॐ श्री गणेशाय नमः। बुधस्तोत्र पीताम्बरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व प्रियङ्गो कनकाश्यामं रूपेण प्रियतं बुधम् सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम् सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः श्यामः स्थिरालस्वकलाविधिज्ञ कौतूहली कोमलवाग्विवासी रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः केतकी द्रुमपत्रावा इन्द्रविष्णु पूजितः गेयो बुधः पण्डितस्वः रोहिणस्व सोमजः कुमारो राजपुत्रस्व ससेव शशिनन्दनः गुरुपुत्रस्वतारेयो विबुधो बोधनस्तदा सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः एतानि बुधनामानि प्रातःकाले पठेन्नरः
बुद्धिर्विवृद्धा तायान्ति बुधपीडा न जायते। ॐ श्री गणेशाय नमः। बुधस्तोत्र। पीताम्बरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता। धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व। प्रियङ्गो कनकाश्यामं रूपेण प्रियतं बुधम्। सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम्। सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः। सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम्। उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः। शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः। सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः। श्यामः स्थिरालस्वकलाविधिज्ञ कौतूहली कोमलवाग्विवासी। रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः। अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः। अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः। गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः। केतकी द्रुमपत्राभा इन्द्रविष्णु पूजितः। ज्ञेयो बुधः पण्डितस्वः रोहिणस्व सोमजः। कुमारो राजपुत्रस्व ससेव शशिनन्दनः। गुरुपुत्रस्वतारेयो विबुधो बोधनस्तदा। सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः। एतानि बुधनामानि प्रातःकाले पठेन्नरः। बुद्धिर्विवृद्धा तायान्ति बुधपीडा न जायते। ॐ श्री गणेशाय नमः। बुधस्तोत्र। पीताम्बरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता। धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व। प्रियङ्गो कनकाश्यामं रूपेण प्रियतं बुधम्। सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम्। सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः। सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम्। उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः। शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः।
सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः श्यामः स्थिरालस्वकलाविधिज्ञ कौतूहली कोमलवाग्विवासी रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः केतकी द्रुमपत्रावा इन्द्रविष्णु पूजितः गेयो बुधः पण्डितस्वः रोहिणस्वः सोमजः कुमारो राजपुत्रस्व ससेव शशिनन्दनः गुरुपुत्रस्वतारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः एतानि बुधनामानि प्रातःकाले पठेन्नरः बुद्धिर्विवृद्धातायान्ति बुधपीडा न जायते। ॐ श्री गणेशाय नमः। बुधस्तोत्र पीताम्बरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व प्रियङ्गो कनकाश्यामं रूपेण प्रियतं बुधम् सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम् सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः श्यामः स्थिरालस्वकलाविधिज्ञ कौतूहली कोमलवाग्विवासी रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः केतकी द्रुमपत्रावा इन्द्रविष्णु पूजितः गेयो बुधः पण्डितस्वः रोहिणस्वः सोमजः कुमारो राजपुत्रस्व ससेव शशिनन्दनः गुरुपुत्रस्वतारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः।
एतानि बुधनामानि प्रातःकाले पठेन्नरः बुद्धिर्विवृद्धा तायान्ति बुधपीडा न जायते। ॐ श्री गणेशाय नमः। बुधस्तोत्र। पीताम्बरः पीतवपुः किरीटिस्वत्भुजो देवदुःखापहर्ता धर्मस्य धृकसोमसुतः सदा मे सिंहादिरूढो वरदो बुधस्व प्रियङ्गो कनकाश्यामं रूपेण प्रियतं बुधम् सौम्यं सौम्यगुणोपेतं नमामि शशिनन्दनम् सोमसूर्यबुधश्रेव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपः जगतां चन्द्रपुत्रो महाद्युतिः सूर्यः प्रियकारी विद्वान् पीडां हरतु मे बुधः शिरीषः पुष्पशण्डाक्षं कपिशीलो युवा पुनः सोमपुत्रो बुधस्त्रेवेव सदा शान्ति प्रयच्छतुः श्यामः स्थिरालस्वकलाविधिज्ञ कौतूहली कोमलवाग्विवासी रजदोत्काममध्यरूपधृक्ष्यादात्राम्रनेत्री द्विजराजपुत्रः अहो चन्द्रसुतः श्रीमान् मागधर्मा समुद्भवः अत्रिगोत्रस्रवस्त्रुबाहो खड्गखेटकधारकः गदाधरो नरसिंहस्तः स्वर्णानाभसमन्वितः केतकीद्रुमपत्राभ इन्द्रविष्णु पूजितः ज्ञेयो बुधः पण्डितस्वः रोहिणस्व सोमजः कुमारो राजपुत्रस्व ससेव शशिनन्दनः गुरुपुत्रस्वतारेयो विबुधो बोधनस्तदा सौम्यः सौम्यगुणोपेतो रक्तदानफलप्रदः एतानि बुधनामानि प्रातःकाले पठेन्नरः बुद्धिर्विवृद्धा तायान्ति बुधपीडा न जायते।